संस्कृत ई पीजी पाठशालायां भवतां भवतीनां च स्वागतं विधीयते। मम नाम हरे राम त्रिपाठी अस्ति। अहं श्री लाल बहादुर शास्त्री राष्ट्रीय संस्कृत विद्यापीठस्य सर्वदर्शन विभागस्य आचार्यः अस्मि। इतः पूर्वं पातंजल योग दर्शनस्य संप्रज्ञात समाधिः अथ च असंप्रज्ञात समाधिश्चेति विषयं स्वीकृत्य व्याख्यानं मया निरूपितम्। इदानीं व्याख्यानेऽस्मिन् पातंजल योगसूत्रस्य साधनपादमधिकृत्य व्याख्यानं करिष्यामि। तत्र पाठ्यांश तत्त्वानि सन्ति। क्रियायोगः, पंचक्लेशाः, योगांगानि च। मम प्रतिपादने ये मुख्याः विषयाः भविष्यन्ति ते सन्ति क्रियायोगः, तपः, स्वाध्यायः, ईश्वर प्रणिधानं, क्रियायोगस्य फलं, पंचक्लेशाः, अविद्या, अस्मिता, रागः, द्वेषः, अभिनिवेशः, हेयाः, विपाकः, स्वस्वामी शक्तयोः स्वरूपोपलब्धि हेतु संयोगः, दृश्यं, योगांगानि, यमाः, नियमाः, आसनं, प्राणायामः, प्रत्याहारः, धारणा, ध्यानं, समाधिः, प्रतिपक्ष भावनम चेति। साधनपादे आदौ क्रियायोगानां निरूपणं विद्यते। क्रियायोगेन समाधिलाभः जायते। यद्यपि क्रियानिरूपणं विद्यते, क्रियायोगेन समाधिलाभः भवति। क्रियायोगस्य फलमस्ति समाधिसिद्धिः। अविद्यादिक्लेशानां दौर्बल्यम् इति। अविद्यादि पंचक्लेशाः भवन्ति, तन्न अविद्यामूलं विद्यते। अन्यक्लेशान् प्रति अविद्या मूलमस्ति इत्यस्यापि निरूपणं पाठेऽस्मिन् भविता। हेयानां निरूपणं प्रकृतिपुरुषयोः संयोगस्य, दृश्यस्य, योगांगानामपि च प्रतिपादनम् अत्र भविता। यद्यपि धारणाध्यानसमाधयः संप्रज्ञातसमाधेः अन्तरंगानि कारणानि भवन्ति, एतेषां निरूपणं विभूतिपादे विद्यते, तथापि योगांगत्वात् अत्रैव निरूपणं मया विधीयते इति। क्रियायोगः व्युत्थितचित्तः अपि योगयुक्तः भवितुम् अर्हति। तत्कथम् इत्याकांक्षायां महर्षिणा पतंजलिना उक्तं तपस्वाध्यायेश्वर प्रणिधानानि क्रियायोगः, चित्तप्रसादनं तपः, ओंकारादिपुरुषसूक्तं, रुद्राष्टाध्याय्याः पाठः, उपनिषदादिशास्त्राणाम् अध्ययनं च स्वाध्यायः, सर्वक्रियाणां परमगुरौ अर्पणं तत्फलसन्न्यासश्च इत्यादयः क्रियायोगपदवाच्यः भवति। एतेभ्यः समाधिसिद्धिः भवति। क्रिया सत्कर्मात्मिकाः, ताश्च क्रियाः तपः। क्रिया सत्कर्मात्मिका, ताश्च क्रियाः तपस्वाध्यायेश्वर प्रणिधानरूपाः भवन्ति। तपः अनादिक्लेश वासनादिभिः सन्नद्धां विविध नव नव विषय तरंग सकुलां चेतसः अशुद्धिं संभिन्नत्ति। तस्मात् तपः शरीर धातु वैषम्यान्नापादकं चित्तप्रसाद संपादकम् आचरणीयं। तदेव चित्तवृत्ति क्लेशादिलय संपादकं जात्यायुर्भोग प्रद कल्मष विनाशकं तप्तकृच्छ चांद्रायण व्रतो पोषणादिना देहेन्द्रियांतःकरण दमन रूपमिति। सात्विक राजसिक तामसंचेति त्रिविधम तपः। तन्न राजसं तामसंच तपः आसुरमेव क्लेशादिवर्धकं हठ धार्मिकम् अतएव
अशास्त्रीयं गतानुगत्या पाखंडादाचरितं दंभाहंकार कामरागादि अभिलाषाभिः कृतं परप्रतारण सोत्तमत्व ख्यापनाज्ञानेन यक्षादि प्रसादार्थं कृतं सात्विकवदाभासमानं पंचाग्नितपनादिकं राज्यधनाद्यपेक्षात्मकञ्च शरीरावयवहस्तादीनां सततं दीर्घकालं गगनसन्मुखमूर्ध्वं स्थिरीकरणेन मांसादिशोषणात् काष्ठवत् खिलीकारणम् इत्याद्यात्मकं तपस्तु योग प्रतिरोधकमेव न तु योग संपादकम् तदनाचरणीयम्। अतएव गीतायाम् उक्तं श्रीकृष्णेन शास्त्रविहितं घोरं तप्यन्ते ये तपो जनाः दम्भाहंकारसंयुक्ताः कामरागबलान्विताः कर्षयन्तः शरीरस्थं भूतग्राममचेतसः मां चैवान्तः शरीरस्थं तान् विद्यासुरनिश्चयान् सत्कारमानसपूजार्थं तपोदम्भेन चैव यत् क्रियते तदिह प्रोक्तं राजसं चलमध्रुवं मूढग्राहेणात्मनो यत्पीडया क्रियते तपः परस्योत्सादनार्थं वा तत्तामसम् उदाहृतम् इति। अतएव राजसं तामसञ्च तपः सदा योगिभिः परित्याज्यमेव। सात्विकं तपः योगिभिः उपास्यम् इति श्रीकृष्णेनोच्यते। सत्त्वानुरूपा सर्वस्य श्रद्धा भवति भारत। श्रद्धामयोऽयं पुरुषो यो यच्छ्रद्धः स एव सः। श्रद्धया परया तप्तं तपस्तत् त्रिविधैः नरैः अफलाकाङ्क्षिभिः युक्तैः सात्विकं परिचक्षते। कामनारहितं तपः सात्विकं भवति। तच्च त्रिविधं कायिकं वाचिकं मानसिकञ्च। तत्र श्रेष्ठदेवानां पूजनं सात्विकानां परमेश्वरपरायणानां पूजनं गुरोः पूजनं विवेकज्ञानयुक्तस्य योगिनः पूजनं मृज्जलादिभिः शरीरशुद्धिः विहितनिषिद्धेषु यथार्ह प्रवृत्ति निवृत्तिमत्वं ब्रह्मचर्यं केनापि निमित्तेन कथमपि प्राणिनाम् अपीडनं व्रतपोषणादिकं चेति शरीरं तपः भवति। अतएव श्रीमद्भगवद्गीतायाम् उक्तं देवद्विजगुरुप्राज्ञ पूजनं शौचमार्जवं ब्रह्मचर्यम् अहिंसा च शारीरं तप उच्यते। प्राणिनाम् अदुःखकरं वाक्यं सत्यं प्रियं हितं च यद्वक्तव्यं तद् वाङ्मयं तपः भवति। अतएव उच्यते अनुद्वेगकरं वाक्यं सत्यं प्रियहितं च यत् स्वाध्यायाभ्यसनं चैव वाङ्मयं तप उच्यते। सत्यवाक्यस्य इतरेषाम् अन्यतमेन द्वाभ्यां त्रिभिर्वा राहित्यः न वाङ्मयं तपः। अतएव उक्तं मनः प्रसाद सौम्यत्वं मौनमात्मविनिग्रहः भावसंशुद्धिरित्येतत् तपो मानसमुच्यते। प्रणवादि पवित्र भगवन्नाम्नां श्रीहरिघनश्याम सहजानंद स्वामीनारायणादीनां जपः पुरुषसूक्त रुद्रमंडल ब्राह्मणादीनां श्रीहर्युपदिष्ट वचनामृत शिक्षापत्रयादीनां च वैदिकानां पाठः वेदानुकूलशास्त्राणां परिशीलनं चेति सर्वं स्वाध्यायः परमेश्वरे सर्वक्रियाणां समर्पणम् ईश्वरस्य प्रणिधानं सर्वपातकनाशकं विवेकख्यातिद्वारा परमेश्वराश्रयणेन परममुक्तिप्रदम् उक्तं च श्रीमद्भगवद्गीतायां यत्करोषि यदश्नासि यज्जुहोषि ददास यत् यत्तपस्यसि कौन्तेय तत्कुरुष्व मदर्पणं कामतो कामतोऽपि वा यत्करोषि शुभाशुभं तत्सर्वं त्वयि सन्न्यस्तं त्वत्प्रयुक्तः करोम्यहं। तथा च पूर्वोक्तस्वरूपं तपः स्वाध्यायः ईश्वरप्रणिधानं च इति क्रियायोगः अस्ति।
क्रियायोगस्य फलं दर्शयति सूत्रकारः। समाधिभावनार्थः क्लेशतनुकरणार्थश्च सम्यग् रूपेण निष्कामरूपेण सेव्यमानः कर्मयोगः कर्मातिरिक्तविषयेभ्यः निवृत्य एकाग्रवृत्तिकत्वं प्राप्नोति, स च सम्प्रज्ञातसमाधिं प्राप्नोति। तस्मिन् काले अविद्यादिपञ्चक्लेशाः स्वकारणे एकाग्रावस्थे चेतसि लयं प्राप्नुवन्ति। तथा च क्रियायोगेन समाधिम् अथ च अविद्यादिपञ्चक्लेशतनुकरणं प्राप्नोति। योगी क्लेशाः पञ्च भवन्ति। अविद्या, अस्मिता, रागः, द्वेषः, अभिनिवेशश्चेति भेदात्। अविद्यानाम् अज्ञानं विपर्ययः वा। बुद्धिपुरुषयोः एकात्मकत्वं स्वरूपतः धर्मतश्च अत्यन्तम् एकस्वरूपापत्तिरिव। विपर्ययः अस्मिता अहंकारः। सुख तत् साधनमात्र विषयक अभिलाषात्मकः रागः। दुख तत् साधनमात्र विषयकाभिलाषात्मकः द्वेषः। संस्कार मात्र लभ्यानां यावतां त्रासजनकानां पदार्थानां साक्षात् परंपरया वानुभवे कृते सत्येव तत्तत्पदार्थ विषयक त्रासपदत्व संस्काराः भवन्ति। तथा च भयस्त्रासः अभिनिवेशः। एते पंच दुःखं ददाति इति क्लेशपदवाच्यः भवति। अविद्या पंचक्लेशेषु अन्यतमः आदिमश्च क्लेशः अविद्या अस्ति। इयम् अस्मिता रागद्वेषाभिनिवेशानां मूलमस्ति। सूत्रकारः आह। अविद्याक्षेत्रम् उत्तरेषां प्रसुप्ततनुविच्छिन्नोद्धाराणाम् अस्मिता रागद्वेषाभिनिवेशानां प्रसवभूमिः अविद्या अस्ति। यस्मिन् चेतसि अविद्या मोहात्मिका शिथिला भवति तत्र क्लेशानाम् अस्मितादीनां नोद्भवः दृश्यते। विपर्ययस्यैव यदा सत्ता भवति तदैव अस्मितादीनाम् उद्भवः भवति। प्रसुप्ततनुविच्छिन्नोदाहरणाम् इति मूलम् अप्रसुप्तपदार्थः चेतसि शक्तिमात्रेण कारणात्मकत्वेन अनागत अवस्थया अवस्थितानां सुस्थित बीजभावानां अविद्यादीनां क्लेशानाम् उत्तरकालीन स्वकार्य जनन सामर्थ्य स्वरूप योग्यतावत्वं। तनुत्वं नाम स्वविरोधि विषयक प्रबल भावाजनित क्षीणता अनुयोगित्वं। तिरोभाव स्वभावत्वं यद्वा विच्छिन्नत्वं तु पुनः पुनः प्राविर्भावेन। कार्यसंपादकत्वं पुनर्विच्छेदः पुनः कार्यसंपादकत्वम् इत्येवं रूपेण यः प्राविर्भाव तिरोभावात्मकः विच्छेद प्रवाहः तदवत्वम्। उदारत्वं तु सर्वदा कार्यजनन समर्थ वृत्तिमत्तया स्थूलावस्थाम्। अस्मितादिक्लेशाः अविद्यायाः भेदाः सन्ति। यतो हि सर्वेषु क्लेशेषु अविद्यैव व्यापिका भवति। अशुचौ शुचि बुद्धिः अविद्या यथा अशुचौ शरीरे शुचित्वाभिमानः इति उक्तम्। स्थानाद्बीजात् उपष्टम्भात् निस्यन्दनात् निधनात् अपि कायमाधेय शौचत्वात् पंडिता ह्यः शुचिं विदुः। स्थानं पुत्र्यादि समवहितं मातुः उदरं बीजं पित्रोः शोणितशुक्रे बीजं पित्रोः शोणितशुक्रम् उपष्टम्भः अशितपीताहार रस प्रचुरता निस्यन्दनः नवद्वारैः लोमछिद्रादिभिश्च धर्मस्वेद विन्दादिक्षरणम्। नवद्वाराणि कर्णद्वय नेत्रद्वय नासिकाद्वय मुखलिंग गुदात्मकानि। निधनं शरीरत्यागश्चेत्यनेन व्याप्तत्वात्। मात्रंशलोमलोहित मांसात्मकैः पित्रंशः स्नायु अस्थि मज्जात्मकैः षट्कोशैः संयुक्तत्वाच्च
शरीरमिदम् अशुचिः वर्तते तत्र शुचित्वस्य ज्ञानमेव विद्या। दुःखबहुलेषु पदार्थेषु सुखस्य ख्यातिरपि अविद्या अस्ति तथा च दुःखप्रचुरे सुखप्रचुरत्वस्य बुद्धिः अविद्या इति। अनात्मनि पदार्थेषु आत्मख्यातिः अविद्या। चेतनादिरिक्तेषु शरीरेन्द्रियान्तःकरणादिषु स्वात्मीयत्वबुद्धिः अविद्या भवति। अयथार्थे यथार्थबुद्धिः यथार्थे अयथार्थबुद्धिः तद्भाववत्सु तद्वत्ता बुद्धिः तद्वत्सु तद्भाववत्ता बुद्धिः परस्परभिन्नयोः पदार्थयोः अभेदबुद्धिश्चेत्यादयः अविद्यायाः भेदाः भवन्ति। अतएव सूत्रकारैरुक्तम् अनित्याशुचि दुःखानात्मसु नित्यशुचि सुखात्मख्यातिः अविद्या इति। अस्मिता बुद्धिपुरुषयोः एकात्मत्वस्य ज्ञानमेव अस्मिता पदवाच्यो भवति। दृक्शक्तिः पुरुषः दर्शनशक्तिः बुद्धिः एतयोः तादात्म्याध्यासः स्वरूपतः धर्मतश्च अस्मिता पदार्थः। अतएव सूत्रकारः आह दृग्दर्शनशक्त्योः एकात्मतेवा अस्मिता दृग्द्रष्टा स च पुरुषो भवति। दृश्यते अनेनेति दर्शनं ज्ञानस्य कारणं बुद्धिः। तयोः भोक्तृभोगसम्बन्धः पुरुषः भोक्ता बुद्धिः भोग्या तयोः योग्यता एव शक्तिः अस्ति। भोक्तृशक्तिः भोग्यशक्तितः अत्यन्तं भिन्ना जडत्वादिविरुद्धचेतनत्वादिधर्मवत्वात्। भोक्तृशक्तिः भोग्यशक्त्यात्यन्तम् असंकीर्णा परिणामित्वादिविरुद्धा परिणाममित्यादिधर्मवत्वात्। एवं अत्यन्तविभिन्नयोः अत्यन्तासंकीर्णयोः अभेदज्ञानसद्भाव एव भोगः कल्प्यते। भार्यापुत्र भृत्यादीनाम् आत्मीयजनानां सुखदुःखादिकमात्मनि अभिमन्यन्ते सः अस्मिता इति। रागः सुखतत्साधनाभिज्ञस्य पुरुषस्य सुखतत्साधनानुस्मरणपूर्वकः सुखतत्साधनमात्रविषयकाभिलाषात्मकः रागपदवाच्यः क्लेशः भवति। स च रागः लोभः तृष्णा विषयप्राप्त्याभिलाषा गर्धः आतुरता चेति शब्देन उच्यते। अतएव पतंजलिः वदति सुखानुशयी रागः सुखम अनुशेते इति सुखानुशयी रागः। व्यासेनापि उक्तं सुखाभिज्ञस्य सुखानुस्मृतिपूर्वः सुखे तत्साधने वा यः गर्धः तृष्णा लोभः स रागः इति। सर्वेषां जनानां लोके प्रथममानन्दप्रदः स्त्रीशब्दादिपञ्चविषयपदार्थेषु तृष्णासन्तानः भवति। स्त्रीशब्दस्पर्शादि सुखानुभवानन्तरं पुनर्पुनर्तथैव तृष्णा जायते। अतएव सुखानुभवः रागं प्रति कारणं भवति। सुखस्य स्मरणेन अपि पुनः पुनः तत्र अभिलाषा जायते। अतः रागं प्रति सुखस्मरणमपि कारणं भवति इति अनुभूयते। स्त्रीशब्दादिविषयाणाम् अपि स्मरणतोपि तान् प्रति रागः जायते। तस्माद् स्त्रीशब्दादिविषयाणाम् अनुभवः अपि विषयाणां स्मरणमपि रागं प्रति कारणं भवति इति ज्ञेयम्। द्वेषः दुःखतत्साधनाभिज्ञस्य पुरुषस्य दुःखतत्साधनानुस्मरणपूर्वकः दुःखतत्साधनमात्रविषयकाभिलाषात्मकः क्लेशः द्वेषः। अस्य अपरं नाम क्रोधः मन्युर्जिघांसा प्रतिथो अनिष्टता विषयदूरीकरणाभिलाषा चेति। दुःखानुशयी द्वेषः इति सूत्रकारः दुःखम् अनुशेते इति दुःखानुशयी। दुःखं तत्साधनस्य ज्ञानं यस्य पुरुषस्य नास्ति तथापि दुःखतत्साधनानां यदा स्मरणं जायते तदनन्तरं दुःखतत्साधनमात्रविषयकाभिलाषा जायते। स च द्वेषः इति। अभिनिवेशः भयः त्रासः
अभिनिवेशः भवति। मरणत्रासः स्वस्मै सुखप्रद पदार्थनाश प्रयोज्यत्रासश्च सर्वदैव यथा ज्ञानयुक्तानां मनुष्य पश्वादि कृम्यन्तानां विद्यते तथा विज्ञस्यापि भवति। यतो हि संस्कारमात्रलभ्यः अभिनिवेशः भवति। लौकिक पदार्थेषु त्रासप्रदत्वसंस्कारैरेव त्राससन्तानः सम्प्रवर्तते। सामान्यतः त्रासं प्रति त्रासप्रदपदार्थविषयक संस्काराणां प्रयोजकत्वं ज्ञेयम्। अतएव महर्षिणा पतञ्जलिना निरूपितं स्वरसवाही विदुषोऽपि तथारूढ़ोऽभिनिवेशः। विज्ञानभिक्षुः वदति यथा अविद्वज्जनस्य तथा विदुषोऽपि स्वरसवाहित्वहेतुना यः क्लेशः अस्ति प्रसिद्धः सः अभिनिवेशः। वाचस्पति मिश्रः अपि वदति इयम् आत्माशिः आत्मनि प्रार्थना मा न भूयं मा भावी भुवं भूयसं जिज्ञासम् इति। न चाननुभूतमरणधर्मकस्य अननुभूतः मरणधर्मः येन जन्तुना न तस्य एषा भवति आत्माशीरभिनिवेशः। मरणभयं प्रत्युदितस्य शरीरस्य ध्रियमाणत्वात् पूर्वजन्मानुभवः प्रतीयते। हेयाः अविद्यास्मितारागद्वेषाभिनिवेशाः क्लेशाः दग्धबीजभावाः प्रतिप्रसवेन चित्तस्य प्रलयेनैव अन्तरङ्गताः भवन्ति। योगिनश्चेतसि प्रलीने सति तेनैव सह प्रलीनाः भवन्ति। ध्यानेन समाधिज प्रज्ञात्मकेन विरोधिना अविद्यास्मिता रागद्वेषाभिनिवेशानां याः तदनुवृत्तयः ताः दातव्याः। यथा पटस्थस्थूलो मलस्तु जले प्रक्षालनेन निर्धूयते ततः क्षारयोगेन सूक्ष्मो मलोपनीयते तथैव क्रियायोगेन स्थूलवृत्तयः हेयाः। ध्यानेन सूक्ष्मवृत्तयः हेयाश्च। अनागत दुःखं हेयं भवति। हेयस्य दुःखस्य कारणीभूता या अविद्या सा विवेकख्यात्या विनाश्या इति। विपाकः आशेरते सांसारिकाः पुरुषाः अस्मिन् इति आशयः। कर्माणाम् आशयः धर्माधर्मौ स च धर्माधर्मात्मकः कर्माशयः क्लेशजन्यो भवति। पुण्यापुण्यकर्माशयः कामक्रोधलोभमोह प्रयोज्यः भवति। यथा कामेन प्रयुक्तः स्वर्गांगनाद्युपभोगम् इच्छन् तत्प्राप्त्यर्थं ज्योतिष्ठोमादिकाम्यकर्मणि प्रवृत्तः भवति जनः तच्च कर्म स्वर्गादिहेतुत्वात् तज्जन्यः धर्मः अपि भवति। कामाद्धर्मोऽपि भवति। शत्रुमारणाय शेनयागः क्रियते तेन अधर्मः भवति। क्रोधात् धर्मः भवति। यथा ध्रुवस्य स्वजनक अपमानजन्यात् क्रोधात् तज्जिगीषया चित्तेन तपश्चरणात्मक प्रयत्नेन धर्मस्य लाभेन अंतरिक्षलोकवासिनाम् उपरि स्थानम् अविचलत्। कस्यापि जनस्य क्रोधात् शिरश्छेदनेन अधर्मः जायते। इत्थं रीत्या धर्माधर्माभ्यासम् अस्मिन्नेव जन्मनि वा जन्मान्तरे जात्यायुर्भोगस्वरूपः विपाकः भवति। अत्र पतञ्जलिः प्रतिपादयति यत् सति मूले तद्विपाकः जात्यायुर्भोगाः। अविद्यादयः पञ्चक्लेशाः यावद् अनभिभूताः भवन्ति तावत् पुण्यापुण्यकर्मणां विपाकः। यद्वा फलं जातिः आयुः भोगश्चेति त्रिविधं समुद्भवति। जातिस्तु मनुष्यत्व पशुत्वादयः बहुकालपर्यन्तम् एकस्मिन् शरीरे सम्बन्धः भोगाश्च शब्दादि पंचविषयाः इंद्रियाणि सुखमात्रा दुःखमात्रा च चित्ते स्थिताः पुण्यापुण्यकर्मजन्य धर्माधर्म विषयक वासनाः यथा यथा पाकं प्राप्नुवन्ति तथा तथा जात्यायुर्भोगात्मकं स्वकार्यम् आरभन्ते। तथा च सिद्धं
क्लेशयुक्तः कर्माशयः जात्यायुर्भोगानां जनको भवति। तस्मात् सक्लेशकर्माशयः जात्यायुर्भोगान् प्रति कारणं भवति इति सिद्धं भवति। स्वस्वामिशक्त्योः स्वरूपोपलब्धि हेतुः संयोगः। यतः दृश्यं तदर्थम अतस्तत् जनितम् उपकारं भजमानः पुरुषः तस्य स्वामी भवति। भवति च तदृश्यम् अस्य स्वं स चानयोः संयोगः शक्तिमन्त्रेण व्यवस्थितः तत्स्वरूपोपलब्धि हेतुः इति वाचस्पतिमिश्रः वदति। पुरुषः स्वामी दृश्येन स्वेन दर्शनार्थं संयुक्तः तस्मात् संयोगात् दृश्यस्य उपलब्धिर्या स भोगः या तो द्रष्टुः स्वरूपोपलब्धिः सः अपवर्गः इति व्यासेन उक्तम्। स्वशक्तिः दृश्यं बुद्धितत्त्वं स्वामिशक्तिः भोक्ता पुरुषः यतः दृश्यं पुरुषार्थमेव अतः तज्जनितम् उपकारं भजमानः आत्मा तस्य स्वामी भवति। अस्य पुरुषस्य स्वं दृश्यं स च बुद्धिपुरुषयोः संयोगः स्वरूपोपलब्धि हेतु भवति। अतएव सूत्रकारैः निरूपितं स्वस्वामिशक्त्योः स्वरूपोपलब्धि हेतु संयोगः। नित्यशुद्ध बुद्ध मुक्त स्वभावस्य पुरुषस्य उपलब्धिस्तु मोक्षः भवति। दृश्य स्वरूपस्य उपलब्धि भोगः भवति। भोगापवर्गात्मकस्य उपलब्धेः कारणं यः भवति सः संयोगः बुद्धिपुरुषयोः संयोगस्य कारणम् अविद्या वियोगस्य कारणं विवेकख्यातिः भवति। दृश्यं दृश्यमात्रस्य चेतनस्य भोक्तुः भोगकर्मतापन्नं दृश्यं भवति। तस्मात् द्रष्टार्थ एव दृश्यस्य बुद्धितत्त्वस्य स्वरूपं भवति। यावत् भोगापवर्गात्मकं प्रयोजनं पुरुषस्य तावत् दृश्यस्य स्वरूपमपि अनुवर्तते। पुरुषार्थे निवर्तिते च सति निवर्तते दृश्यं। दृश्यं बुद्धितत्त्वमस्ति तच्च सत्त्वरजस्तमांसि इति त्रिगुणात्मकं। सत्त्वस्य स्वभावः प्रकाशः वर्तते। रजसः स्वभावस्तु प्रवृत्तिः तमसः स्वभावस्तु नियमनम् इति। सत्त्वगुणेन पदार्थाः प्रकाश्यन्ते। सत्त्वसमुद्रे केतु शान्तां स्वां वृत्तिम् उपलभ्य यथावत् कार्यम् अनुभूय निर्वर्तयति। सत्वं रजोगुणेन चलितं सत् कार्यं जनयेत् यद्यावरकेन तमसान् नियम्येत इति रजसः प्रवर्तकत्वं। तमसः प्राधान्ये सति तु किमपि कार्यं न भवति। अतः तमसः नियमन प्रयोजनम्। महत्तत्वम् अहंकारः एकादशेन्द्रियाणि पंचतन्मात्राणि पंचमहाभूतानि च पुरुषस्य भोगापवर्गार्थं प्रवर्तन्ते। एतानि तत्त्वानि दृश्यम् इति शब्देन उच्यते। योगांगानि योगस्य अष्टौ अंगानि भवन्ति। यम नियमासन प्राणायाम प्रत्याहार धारणा ध्यान समाधयः इति। यम नियमादीनाम् अनुष्ठानात् यात्यायुर्भोगजनकस्य पंचक्लेशात्मकस्य अविद्यादीनां क्षयः। यम नियमादीनाम् अनुष्ठानात् जात्यायुर्भोगजनकानां पंचक्लेशानां क्लेशात्मकानां अविद्यादीनां क्षयः भवति। यथा यथा अशुद्धिः क्षीयते तथा तथा ज्ञानस्य दीप्तिः सत्त्वपुरुषान्यताख्यातिपर्यन्तं विवर्धते। यमाः पंच भवन्ति। नियमाः अपि शौचादि पंच भवन्ति। आसनानि चतुरशीतिः भवन्ति। प्राणायामः त्रिविधः। अन्यत् सर्वम् अग्रे प्रतिपादयामि। यमाः अहिंसा सत्यम् अस्तेयं ब्रह्मचर्यम् अपरिग्रहश्चेति पंचयमाः भवन्ति। अहिंसा सर्वथा सर्वदा सर्वभूतानाम् अनभिद्रोहः अहिंसा भवति। अविद्रोहस्तु त्रिधा भवति कायेन वाचा मनसा चेति। स्वपर दुःखोत्पादकम् आचरणं हिंसा काय हिंसा। स्वपर दुःखोत्पादक शब्द प्रयोगः हिंसा वाचिक हिंसा। स्वपर द्रोह गर्भम संकल्पनम मानसिक हिंसा। पूर्वोक्त त्रिविध हिंसायाः अभावः अहिंसा भवति। अहिंसायाः विषये शास्त्रेषु निरूपितं विद्यते। श्रुतिः वदति
मा हिंस्यात् सर्वभूतानि विज्ञानेश्वरः वदति साधारणो धर्मः अहिंसादि। श्रीमद्भगवद्गीतायां यस्मान्निद्विजते लोकः लोकान्नोद्विजते च यः हर्षामर्षभयोद्वेगैर्मुक्तो यः स च मे प्रियः। श्रीमद्भागवते तस्मान्न कस्यचिद्रोह माचरेत् स तथाविधः आत्मनः क्षेममन्विच्छन् दोग्धुर्वै परतो भयम्। स्वामिनारायणेन उक्तं कस्यापि प्राणिनो हिंसा नैव कार्यात्रमानवैः सूक्ष्मयूकामत्कुणादेरपि बुद्ध्या कदाचन देवता पितृयागार्थमप्यजादेश्च हिंसनं न कर्तव्यमहिंसैव धर्मः प्रोक्तोऽस्ति यन्महान्। वाङ् मनसोः जाथार्थ्यं सत्यं परमात्मकं ज्ञानं भवति तथैव मनुष्याणां प्रवृत्तिर्जायते वञ्चनं भ्रान्तं वा विपर्यात्मकं वाक्यं यदि प्रयुज्यते तर्हि तद्वाक्यं स्वपरहितकारकं न भवति असत्ययुक्तत्वात्। वञ्चनभ्रान्तिरहितस्य वाक्यस्य प्रयोगे सति सर्वभूतस्य कृते उपकारकं तद्वाक्यं भवति सत्यमिति। सत्यमप्रियानृतवर्जितं यथाभूतार्थवचनं भगवद्रामानुजाचार्यैः उक्तं सत्यं यथा दृष्टार्थगोचरभूतहितवाक्यम् अस्तेयं परस्वाद्यनाहरणं स्तेयन्तु बलात् प्रत्यक्षं परोक्षं वा परस्वाद्याहरणं न हर्तव्यं परधनम् इति धर्मः सनातनः। उपहृत्य परस्यार्थं दानं यस्तु प्रयच्छति स दाता नरकं याति यस्यार्थस्तस्य तत्फलम्। स्तेयन्तु काय वाङ् मनोभिः त्याज्यमिति लिङ्गपुराणे उक्तम्। अनादानं परास्वाना मापद्यापि विचारतः मनसा कर्मणा वाचा तदस्तेयं समासतः। ब्रह्मचर्यं गुप्तेन्द्रियस्य उपस्थस्य संयमपूर्वकः अष्टधा स्त्रीपरित्यागः। अतएव ब्रह्मसंहितायाम् उक्तं वर्तते ब्रह्मचर्यं सदा रक्षेत् अष्टधा लक्षणं पृथक् स्मरणं कीर्तनं केलिः प्रेक्षणं गुह्यभाषणं संकल्पोऽध्यवसायश्च क्रियानिवृत्तिरेव च। एतन्मैथुनम् अष्टाङ्गं प्रवदन्ति मनीषिणः। लिङ्गपुराणे मैथुनस्य अप्रवृत्तिः हि मनोवाक्कर्मणः ब्रह्मचर्यमिति प्रोक्तं। यतीनां ब्रह्मचारिणां ब्रह्मचर्यस्य फलमस्ति वीर्यलाभः अपरिग्रहः भोगसाधनानाम् असङ्ग्रहः इन्द्रियान्तःकरणानाम् अविद्यास्मितारागद्वेषाभिनिवेश पंचक्लेशोत्पादकपदार्थयोगः संग्रहः। अहिंसा मत्स्य हिंसकस्य मत्स्येषु एव हिंसा नान्यत्र इति जात्यवच्छिन्नः। नियमाः शौचं सन्तोषः तपः स्वाध्यायः ईश्वरप्रणिधानं चेति पञ्चनियमाः भवन्ति। अत्र शौचं द्विविधं भवति बाह्यम् आन्तरं च। तत्र बाह्यं मृदादिना शरीरावयवसंशुद्धिः जलस्नानेन पञ्चगव्यप्राशनेन शरीरान्तरनाद्रिकादिशुद्धिः शरीरम्। आन्तरं यथा अविद्यास्मितारागद्वेषाभिनिवेशाः पंचक्लेशाः काम क्रोध लोभ मोह मद मान मात्सर्याहंकारेष्यासूया कापट्यादयश्च दोषाः चित्तकषाया इत्युच्यन्ते। तेषां मलानां प्रक्षालनं शब्दादिमायिक विषयानुपातित्वरूपो दोषः तस्य निरोधोऽपि शौचमान्तरमुच्यते। मोक्षशास्त्राणाम् अध्ययनं प्रणवादिजपश्च स्वाध्यायः। वस्तुतः वेदानां भारतीयदर्शनानाम् अन्येषां शास्त्राणां पुराणादीनां च अध्ययनमेव स्वाध्यायः। ईश्वरप्रणिधानं तु परमेश्वरे सर्वकर्मसमर्पणं विष्णुपुराणे नियमविषये उक्तं च। ब्रह्मचर्यमहिंसा च सत्यास्तेया परिग्रहान् सेवेत योगी निष्कामो योग्यतां स्वमनोनयन्। आसनस्य लक्षणं निरूपयन्नाह सूत्रकारः स्थिरसुखमासनम्
आश्यते अनेन इति आसनं सुखयति इति सुखं तादृशं सत् स्थिरं यत् इति एवञ्च सुखप्रदत्वे सति शरीरनिष्ठ स्थिरत्वम् आसनस्य लक्षणं। यद्यपि आसनानि असंख्यानि भवन्ति तथापि नव आसनानि व्यासभाष्ये प्रतिपादितानि सन्ति। पद्मासनं, वीरासनं, भद्रासनं, स्वस्तिकं, दण्डासनं, सोपाश्रयं, पर्यङ्कं, क्रौञ्च निषदनं, हस्तिनिषदनम्, उष्टनिषदनं, समसंस्थानं, स्थिरसुखं यथा सुखं चेत्। आसनजयात् शीतोष्णादि कामक्रोधादिभिर्न अभिभूयते। प्राणायामः आसनस्य सिद्धे सति बाह्यवायोः आचमनं श्वासः, उदरे स्थितस्य वायोः निःसरणं प्रश्वासः, तयोः स्वाभाविकगतिविच्छेदः प्राणायामः। पूरककुम्भकरेचकभेदेन प्राणायामः त्रिविधो भवति। श्वासस्य सद्भावः पूरक प्राणायामः, प्रश्वासस्य सद्भावः रेचक प्राणायामः, श्वास प्रश्वासयोः विच्छेदः कुम्भक प्राणायामः। प्रत्याहारः इन्द्रियाणि विषयेभ्यः प्रतीपम् आह्रियन्ते अस्मिन् इति प्रत्याहारः। स्वस्वविषयैः सह सन्निकर्षः यदा इन्द्रियाणां न भवति अथ च चित्तस्य स्वरूपम् इन्द्रियाणां यदा भवति तदा प्रत्याहार शब्दस्य व्यवहारो जायते। अतएव सूत्रकारः आह स्वविषया संप्रयोगे चित्तस्वरूपानुकार एवेन्द्रियाणां प्रत्याहारः। धारण यस्मिन् देशे ध्येयं चिन्तनीयं तत्र ध्यानाधार देश विषये चित्तस्य यो बन्धः सैव धारण। स्थूल सूक्ष्मादि किमपि विषय स्वरूपं कारणवृत्तिषु धार्यं यत् सा धारणा इत्यनेन उच्यते। यानि पृष्ठे मूलाधार नामकं चतुर्दलकमलं चक्रं विद्यते तत्र गणेशदेवस्वरूपे धारणां विदध्यात्। एवं लिंगमूले स्वाधिष्ठान नामकं षट्दलकमलं विद्यते तत्र ब्रह्मदेशे धारणां कुर्यात्। नाभिप्रदेशे मणिपूरक नामकं दशदलयुतं कमलं विद्यते तत्र विष्णुधारणां सम्पादयेत्। हृदयदेशे अनाहत नामकं द्वादशदलयुतं कमलं विद्यते तत्र रुद्रे धारणां निवर्तयेत्। कंठप्रदेशे विशुद्ध नामकं षोडशदलयुतं कमलं विद्यते तत्र सदाशिवस्वरूपे धारणां सम्पादयेत्। ध्यानं तत्र प्रत्यैकतानता ध्यानं यस्मिन् विषये धारणा भवति तत्र चित्तवृत्तेः एकाग्रता ध्यान शब्देन उच्यते। ध्यायते स्थूल सूक्ष्मादि यत् किमपि स्वरूपं यत्र वृत्तिषु तद् ध्यानम् इति। वायुपुराणे व्यासेन उच्यते तद्रूप प्रत्ययैकाग्र्यं सन्ततिश्चान्य निस्पृहा तदध्यानं प्रथमैरङ्गैः षड्भिर्निष्पाद्यते नृप। ईश्वर गीतायां देशावस्थितिमालक्ष्य बुद्धिर्या वृत्तिसन्ततिः वृत्त्यन्तरैरसंस्पृष्टा तद्ध्यानं सूरयो विदुः। समाधिः ध्यानं तु आभ्यन्तरं बाह्यं चापि भवति। समाधिः तदेवार्थमात्र निर्भासं स्वरूप शून्यमिव समाधिः। तदेव ध्यानं यदा ध्येयस्वरूपमात्रस्य प्रकाशकं स्वध्यानाकाररूपेण रहितमिव यदा भवति तदा समाधिर्भवति। प्रतिपक्षभावनं वितरकाः दश भवन्ति। हिंसा, असत्यं, स्तेयम्, अब्रह्मचर्यं, परिग्रह, अशौचम, असंतोषः, अतपः, अस्वाध्यायः। ईश्वर प्रणिधानाभावश्चित्यनुकूला वृत्तिर्वितरकः इति। हिंसादयः वितरकाः कृता वा कारिता वानुमोदिता च इत्येवं रूपेण हिंसादीनां 21 भेदाः भवन्ति। हिंसाः दुःखाज्ञानानन्तफलाः भवन्ति इत्येतन्मुख्यं प्रतिपक्षभावनं। विषयसंग्रह साधनपादस्य ये मुख्याः विषयाः सन्ति तान् सर्वान् स्वीकृत्य तेषां संक्षिप्तविवेचनं पाठेऽस्मिन् मया विहितं। विशेषतः क्रियायोगस्य पंचक्लेशानां हेयस्य विपाकस्य प्रकृतिपुरुषसंयोगस्य दृश्यस्य योगांगानां च निरूपणम् अत्र संक्षिप्तरूपेण मया प्रतिपादितमिति। कतिविधानि तपांसि भवन्ति तस्य प्रयोजनं किं? मनसः प्रसादस्य प्रयोजनम्, अविद्यायाः अस्मितायाः रागस्य द्वेषस्य अभिनिवेशस्य च स्वरूपं प्रयोजनं च यथा शास्त्रं प्रतिपादितं। के हेयाः सन्ति तेषां कारणं किमित्यपि पाठेऽस्मिन् निरूपितं विद्यते। स्वस्वामिशक्त्योः स्वरूपोपलब्धिहेतुः कः इति जिज्ञासायाः समाधानमपि अत्र विद्यते। समाधौ बहिरङ्गानां योगाङ्गानां यमनियमासन प्राणायाम प्रत्याहाराणां निरूपणं साधनपादे उपलभ्यते। एतेषां निरूपणपूर्वकम् अन्तरङ्गत्वात् धारणाध्यानसमाधीनामपि प्रतिपादनं पाठेऽस्मिन् मया विहितमिति।
समाधौ वितर्काः प्रतिबन्धकाः भवन्ति तेषां निराकरणमपि अत्यावश्यकम् अस्ति इति धिया तस्यापि निरूपणं योगशास्त्ररीत्या विमर्शितमिति। शुभमस्तु। धन्यवादः।